क्वथिकनात्र स्रस्तरमस्ति मनाः प्रस्तरस्थले ग्रामे उन्नतपयोधरं प्रेक्ष्य यदि वससि तद्वस। अत्र सत्थरादिशब्दशक्त्या यदि उपभोगक्षमः अस्ति तदास्व इति वस्तु युज्यते। सत्थर आदिशब्दः, सत्थरशब्दः पुनः पयोधरशब्दः, एताभ्यां शब्दाभ्यां यदि उपभोगक्षमः अस्ति तर्हि वसतु इति अर्थः विद्यते। पयोधरपर्यायशब्दः प्रयुज्यते चेत् अथवा सत्थरपर्यायशब्दः प्रयुज्यते चेत् अयं ध्वनिः न भवति, एष एव शब्दः भवेत्। तस्मात् शब्दपरिवर्तनम् अत्र न शक्यते। शब्दपरिवृत्ति असहत्वम् एव शब्दशक्तित्वम् इति उच्यते। शब्दशक्तित्वं नाम शब्दपरिवृत्ति असहत्वं, परिवृत्तिर्नाम परिवर्तनम्। किं क्रियते? संस्कृतेन अनुवादस्तु द्विधा भवति, शास्त्रं स्रस्तरम्। एकवारं न भवति, किन्तु एकवारमेव रूपद्वयं निष्पद्यते, रूपद्वयानुसन्धानं भवति। पश्यतु, संस्कृतभाषायां लिखितमस्ति वयं पठामः इति भिन्नम्। भवान् संस्कृतमपि जानाति, प्राकृतमपि जानाति। प्राकृतभाषाकमिदं पद्यं भवान् पठति, पथिकनात्र सत्थरमस्ति इति पठति। अनुवादः स्वयं लभ्यते अस्माभिः। अनुवादे स्वीक्रियमाणे अयमनुवादः स्वीकरणीयो वा, अयमनुवादः स्वीकरणीयो वा इति स्वयं संशयः भवति। सहस्रः इदानीम् अस्माभिः न ज्ञायते तथा लिखितं भवति इति भिन्नं। स्वयं ज्ञानकाले, स्वयं तस्य प्रतीतिकाले अस्माभिरेव स्वीक्रियमाणे सति रूपद्वयानुसन्धानं भवति। रूपद्वयानुसन्धाने जायमाने अर्थद्वयम्। सत्थरशब्दः तथा करोति। स्वप्राकृते सत्थरम् इति प्रयुज्यते चेत् शास्त्रमित्यपि अर्थः, स्रस्तरमित्यपि अर्थः, श्लिष्टः शब्दः। एवं श्लेषश्लोकस्य अन्यभाषानुवादे क्रियमाणे किं भवति? तथैव स्यात् खलु। सर्वदो माधवः पायात् सयो गङ्गामदीधरत् इत्यस्य आङ्ग्लानुवादं कुरुत इति क्रियते चेत् किं क्रियते? अर्थरूपद्वयमपि युगपत् वक्तुं न शक्यं, सहस्रः भिन्नः। मूलं किम् अस्ति? तस्मात् सत्थरादिशब्दशक्ति, सत्थर इति शब्दस्य तावत् सामर्थ्यम्। उपभोगक्षमः अस्ति चेत् तिष्ठतु इति वस्तु व्यज्यते, अर्थात् शब्दशक्तिमूलकः वस्तुध्वनिः। इदानीं शब्दशक्तिमूलकः न
सत्यं शब्दशक्तिमूलकः अलङ्कारध्वनिः, वस्तुध्वनिः अलङ्कारध्वनिः। वस्तु नाम केवलं विषयः, अलङ्कारः रूपक उपमा उत्प्रेक्षाद्यलङ्कारः। अलङ्काररूपी अर्थः ध्वन्यते चेत् अलङ्कारध्वनिः। अलङ्काररूपो यथा, पूर्वं दत्तः एव श्लोकः अत्र पुनः केवलम् अनूदितः। दुर्गालङ्घितविग्रहो मनसिजं सम्मीलयं तेजसा, दुर्गालङ्घितविग्रहो मनसिजं सम्मीलयं तेजसा, विश्वगुरुतो भूहिः व्यवस्थि दुर्गालङ्घितविग्रहो मनसिजं सम्मीलयं तेजसा, गामाक्रम अंतिमचरणम्। उद्यद्राजकलो गृहीत ग्रीमा विश्वगुरुतो भूगिभिः नक्षत्रेश कृतेक्षणो गिरिगुरौ गाढां रुचिं धारयन् कामाक्रम्य विभूतिभूषिततनुं राजत्युमावल्लभः। दुर्गालङ्घितविग्रहः इत्यादि श्लोकः। अस्मिन् श्लोके शब्दशक्तिमूलकः अलङ्कारध्वनिः अस्ति। कथं ज्ञायते? उमादेवी इति काचित् राज्ञी, तस्याः वल्लभः भानुदेव नृपतिः। भानुदेव नृपतेः वर्णनं कश्चित् कृतवान्, चन्द्रशेखरसान्दिविग्रहितः। भानुदेव नृपतिः प्रकृतः, तस्य वर्णने क्रियमाणे ईदृशान् शब्दान् प्रयुक्तवान्। दुर्गालङ्घितविग्रहो मनसिजं सम्मीलयं तेजसा, प्रोद्यद्राजकलो गृहीतगरिमा विश्वगुरुतो भोगिभिः नक्षत्रेश कृतेक्षणो गिरिगुरौ गाढां रुचिं धारयन् गामाक्रम्य विभूतिभूषिततनुं राजत्युमावल्लभः। उमावल्लभः राजति। अत्र प्रकृतः अस्माभिः भानुदेव नृपतिपरकः अर्थः स्वीक्रियते। दुर्गालङ्घितविग्रहो, दुर्गः तस्य फोर्ट्, दुर्गः बलिष्ठः अस्ति इति कारणात् तस्य अन्तः प्रविश्य शत्रवः युद्धं कर्तुं न शक्नुवन्ति। तस्मात् दुर्गकारणात् अलङ्घितः विग्रहः युद्धं यस्य सः, यस्य युद्धम् आक्रान्तुं शत्रवः न पारयन्, दुर्गकारणं दुर्गालङ्घितविग्रहः। तेजसा स्वकान्त्या मनसिजं सम्मीलयन्, मन्मथमपि आच्छादयन् अधः कुर्वन्। प्रोद्यद्राजकलः, राजाः ये सन्ति, नवीनाः राजानः ये सन्ति, उदयन्तः तरुणराजाः, तेषां समूहः राजकं, प्रोद्यद्राजकं लाति, आनीय कारागृहे स्थापयति। तरुणः कश्चित् राजा कुत्रचित् उत्पन्नः चेत् कारागृहे आनीय स्थापयेत्। गृहीत गरिमा, गरिमाणं गृहीतवान् अस्ति, महत्वधारी। विश्वगुरुतो भोगिनः सुखापेक्षकाः, भोगेच्छवः, तैः विश्वगुरुतः। भोगिनः ये सन्ति ते नृपतिं परितः तिष्ठन्ति, परिचयात्, आत्मीयः मित्रम् इत्यादि कारणं पुरस्कृत्य तत्रैव तिष्ठन्ति। मिनिस्टर् एकः तिष्ठति चेत् तस्य
पार्श्वे तस्य आत्मीयाः तिष्ठन्ति, तस्य कार्यानं गेस्ट हाउस इत्यादिकं सर्वं यूस् करोति भोगिनः। नक्षत्रेश कृतेक्षणः, एषः क्षत्रेश कृतेक्षणः न, क्षत्रेशाः क्षत्रिय वरिष्ठाः, तैः एषः कृतेक्षणः, कृतदृष्टिः नास्ति, अर्थात् एनं ते द्रष्टुं न शक्नुवन्ति, अस्मिन् जने दृष्टिं स्थापयितुं न शक्नुवन्ति। एषः पुरस्तात् आगच्छत्य साक्षात् द्रष्टुं न पारयति, पार्श्वमेव पश्यति। क्षत्रेश कृतेक्षणः अयं न। गिरिगुरौ गाढां रुचिं धारयन्, गिरिगुरुः शिवः, शिवे गाढां रुचिं धारयन्, गाढाम् आसक्तिं धारयन्, गाम् आक्रम्य समग्रं भूमण्डलमेव आक्रम्य स्वकीर्त्या तेजसा पराक्रमेण भूमण्डलम् एव व्याप्य स्थितः गां भूमिम् आक्रम्य विभूतिभूषिततनु। विभूतिः नाम संपत्, सुवर्णादिकं, सुवर्णं रत्नम् इत्यादिकं तद्भूषितदेहः। उमावल्लभः राजति, भानुदेवनृपतिः राजति। शिवपरकः अपि अर्थः अस्ति। दुर्गालङ्घितविग्रहः, दुर्गया आक्रान्तदेहः, अर्धनारीश्वरस्वरूपे तद्दृश्यते। तेजसा, स्वकीय नेत्र तेजसा अग्निना मनसि मन्मथं नाशितवान्। प्रोद्यद्राजकलः, राजशब्दस्य अर्थः चन्द्रः इत्यपि अस्ति। उदयचन्द्रकलाधारी, राजस्य कला यस्य सः, प्रोद्यद्राजस्य कलाखण्डः यस्य सः, प्रोद्यद्राज कलः, कलः प्रोद्यद्राज कलो गृहीतगरिमा अर्थः समानः। विश्वगुरुतो भोगिभिः, भोगिनः सर्पाः, सर्पैः विश्व परितः पूर्णतया वृतः आवृतः। नक्षत्रेश कृतेक्षणः, नक्षत्रेशः चन्द्रः, चन्द्रेण कृतईक्षणः, कृतदृष्टिः, उपरि चन्द्रः अस्ति, शिवमेव पश्यति सर्वत्र। गिरिगुरौ गाढां रुचिं धारयन्, गिरिगुरुः हिमालयः, गिरीणां ज्येष्ठः गिरिगुरुः हिमालयः, तस्मिन् अत्यन्ताम् आसक्तिं धारयति। कैलासे एव शिवः तिष्ठति। सः विभूतिभूषिततनुः अस्ति। विभूतिशब्दस्य भस्म इत्यप्यर्थः। भस्मोद्धूलितविग्रहो इति वर्ण्यते शिवः। भस्मलेपनं करोति प्रत्यहं शिवः, श्मशानभस्म। गामाक्रम्य, वृषभम् आक्रम्य, गौ गावो गावः गाम्, वृषभध्वजः इत्येव प्रसिद्धः। अयं शिवस्य वाहनं भवति नन्दी, वृषभः। गाम आक्रम्य अयम् उमावल्लभः, पार्वत्या पार्वतीप्रियः राजते। शिवपरकः अपि अर्थः। इदानीं प्रश्नः, एवं व्यर्थकशब्दप्रयोगं कविः किमर्थं कृतवान्? एकस्मिन् पार्श्वे भानुदेवनृपतिपरकः अर्थः, अपरस्मिन् पार्श्वे शिवपरकः।
एवं व्यर्थक श्रमेण कृतं सहजतया एवं शब्दाः न उत्पद्यन्ते। एवं निर्माणं कर्तव्यं बुद्धिपूर्वकम्। तो हि कथञ्चित् व्यर्थकप्रयोगः शक्यते, हरिष्येते इति प्रयुज्य व्यर्थकप्रयोगः क्रियते मया इति वक्तुं शक्यते। एवं न, अभीष्टयोः द्वयोः अर्थयोः प्रतिपादनार्थम् उचितान् शब्दान् कश्चित् चिनोति चेत्, सङ्गृह्णाति चेत् बुद्धिमान्। यथा कथञ्चित् व्यर्थकान् शब्दान् सर्वे प्रयोक्तुं वदन्ति, यथा कथञ्चित् सामग्र्येण अभीष्टयोः अर्थयोः प्रतिपादनार्थं शब्दः आवश्यकः। अभीष्टयोः अर्थयोः कविः तथा कृतवान्। किं कारणम्? तस्य एकशब्द एकश्लोकविन्यासेन एकश्रमेण भानुदेवनृपस्य शिवस्य च अर्थं प्रतिपादयन् अस्ति चेत् भानुदेव शिवयोर्मध्ये एषः सादृश्यं वक्तुमिच्छति। तस्मात् एतेन श्रमेण तमपि अर्थं प्रतिपादयितुं बुद्धिपूर्वकं प्रयासं कृतवान्। अन्यथा किमर्थम् एवम् आनीयते? सादृश्यं वर्णनीयमस्ति। कवेः विवक्षा अन्यथा तथा प्रयासं न करोति। छन्दोबद्धं पद्यमेव कर्तुं प्रयतन्ते च जनाः। तत्र पुनः व्यर्थकशब्दप्रयोगः, तत्रापि अभीष्टयोः द्वयोः अर्थयोः प्रतिपादनार्थं योग्याः शब्दाः। महान् श्रमः अस्ति, वृथा न करोति तत्। अन्यः कश्चन श्लोकः अस्ति, उच्चरद्भूरिकीलालः शोभते वाहिनीपति, शुशुभे वाहिनीपति। वाहिनीपतिः शुशुभे, वाहिनीपतिः शोभितवान्। सः कीदृशः? उच्चरद्भूरिकीलालः। वाहिनीपतिः उच्चरद्भूरिकीलालः इति शब्दश्रवणेन द्वौ अर्थौ स्फुरतः। सेनापतेः वर्णनं प्रवृत्तमस्ति वस्तुतः। वाहिनी नाम सेना, सेनापतिः शुशुभे। प्रायः युद्धे सः जयं प्राप्तवान्, शोभते इदानीं। वाहिनीपतिः शोभते, शुशुभे शुशुभे अशोभत, शोभितवान्। कीदृशः सः? उच्चरद्भूरिकीलालः। उच्चरत् उद्गच्छत्, उपरि आगच्छत्, बहिरागच्छत्। भूरि रक्तः, कीलालं नाम रक्तं। बहिः आगच्छत्, भूरि अधिकं, कीलालं रक्तं यस्य। युद्धे खड्गादिप्रयोगः कृतः इति कारणात् मध्ये मध्ये क्षतिः उत्पन्ना अस्ति, रक्तादिकं बहिः आगच्छति। किन्तु जयशाली अस्ति, शोभते। उच्चरद्भूरिकीलालः शुशुभे वाहिनीपति। अपरापि अर्थः उक्तः अस्ति समुद्रपरकः। उच्चरत् उद्गच्छत्, उपरि गच्छत्, कीलालं जलं। पयः कीलालमृतं जीवनं वनं वनं, कीलालं जलम् इत्यपि अर्थः। उद्गच्छत् अधिकजलः। वाहिनीपतिः नदीपतिः। वाहिनी नदी इत्यप्यर्थः। नदीपतिः शुशुभे, समुद्रः अपि शुशुभे। समुद्रतीरे कुत्रचित् युद्धं जातमस्ति।
समुद्रस्य यत् गाम्भीर्यादिकं महत्त्वादिकमस्ति तत् सेनापतौ अपि प्रदर्शनीयमस्ति। तस्मात् कविः किं कृतवान्, व्यर्थकपदप्रयोगेण सेनापतिं समुद्रं च वर्णयति, किन्तु प्रकृतः अर्थः सेनापतिरूपः अर्थः सः स्वीक्रियते, अपरः अपि अर्थः स्फुरत्येव व्यर्थकशब्दप्रयोगात्। किमर्थम् अन्यम् अर्थं स्वीकृतवान् इति चेत् अदृश्यस्य प्रतिपादनार्थं। वाहिनीपतिः वाहिनीपतिः इव, वाहिनीपतिः सेनापतिः वाहिनीपतिः इव। दुर्गालङ्घितविग्रहो इत्यादि श्लोके, दुर्गालङ्घितविग्रहो इत्यादि श्लोके कृते सति व्यर्थानुसन्धाने जाते सति उमावल्लभः उमावल्लभ इव भानुदेवः नाम शिवः इव अस्ति। सादृश्यम् उपमालङ्कारः। सादृश्यम् इति सुन्दरं भवति तर्हि उपमालङ्कारः। सादृश्यं सुन्दरं न भवति चेत् न अलङ्कारः। घटः इव पटः अस्ति इति न अलङ्कारः। सादृश्यं किञ्चित् वर्णितं किन्तु सुन्दरं न भवति। सुन्दरं नैयायिकानां सुन्दरं स्यात्, सहृदयानां तद् न सुन्दरम्। सहृदयाः यदि एतत् सुन्दरमिति कथयन्ति तत् साहित्ये प्रमाणम्, नैयायिका साहित्ये न प्रमाणम्। अयं घटः सः घटः इव अस्ति उच्यते चेत् सादृश्यं वर्णितं चेदपि तत् न सुन्दरम्। वागर्थः इव सम्पृक्तौ इति उच्यते, सुन्दरं सादृश्यम् अनुभूयते। सहृदयाः तत्र प्रमाणम्। अत्रापि तथैव भानुदेवनृपतिः शिवः इव अस्ति चेत् सुन्दरं सादृश्यम्। अयं युद्धे क्षतदेहः जयशाली रक्तसिक्तदेहः एषः सेनापतिः समुद्रः इव गाम्भीर्यं ध्वन्यते। समुद्रः इव अस्ति। एषः किं विवृतः अत्र प्राकरणिकस्य उमानाम महादेवी वल्लभ भानुदेव नाम नृपतेः वर्णने प्राकरणिकः भानुदेव नृपति, सः उमानामक महादेवी वल्लभ, महादेवी नाम महाराजी, तस्य प्राकरणिकस्य प्रासंगिकस्य प्रकृतस्य तस्य नृपतेः वर्णने प्रसक्ते सति द्वितीयार्थसूचितम् अप्राकरणिकस्य पार्वती वल्लभ रूपस्य वर्णनम् असम्बद्धं मा प्रकाङ्क्षीत्। सम्यक् उक्तम्। पार्वती वल्लभः इति अर्थः स्वीकृतः। भानुदेव नृपतेः वर्णने प्रसक्ते सति शिवपरकस्यापि अर्थस्य योजनं कृतवान्। किमपि प्रयोजनं स्यात्। फलं विना कवि तथा प्रयासं न करोति। वृक्षं वर्णयतु इति चेत् वृक्षस्य वर्णनकाले एव महता श्रमेण शिलामपि वर्णयति। किमर्थं भवान् एवं करोति इति वयं पृच्छामः। किमपि प्रयोजनं विना एवं डबल् न करोति, डबल् गेम् न करोति। प्रयोजनं विना पुष्पमानयतु इति अहम् उक्तवान्, फलमपि आनयति। तदा अहं पृच्छामि किमर्थम् आनयति फलं? पुष्पमहम् उक्तवान्। प्रश्नः उत्पद्यते खलु। सभिका उक्तवन्तः भानुदेवं वर्णयतु, चन्द्रशेखरसान्धिविग्रहः वर्णितः। तदा अन्ये पृष्टवन्तः किमर्थं शिवपरकः अपि अर्थः त्वया प्रतिपादितः? प्रश्नः भवति।
जलमानयतु इति उक्तवान्, चायमपि आनयतु। अरे चायमानयतु इति मया न उक्तम्, किन्तु भवान् बुद्धिमान् यदि आनीतवान् तर्हि अस्ति किमपि प्रयोजनम्। अबुद्धिमान् किमपि करोति, अबुद्धिमतां कार्यं शास्त्रेण स्वीक्रियते, बुद्धिमतामिदं सत्यम्। तर्हि भानुदेववर्णने प्रसक्ते सति शिववर्णनमपि कविः कृतवान्। तदेव कथयति, द्वितीय अर्थसूचितम् अप्राकरणिकस्य पार्वतीवल्लभस्य वर्णनम्। पार्वतीवल्लभः शिवाय अस्ति, तस्य वर्णनम् अप्रकृतं वस्तुतः। तत् अप्रकृतं, व्यर्थं मा प्रकाङ्क्षी, व्यर्थतां मा गच्छेत्, तत्र व्यर्थता प्रसक्तिः न भवेत् इति कारणात् ईश्वरभानुदेवयोरुपमानोपमेयभावः कल्प्यते। ईश्वरभानुदेवनृपयोर्मध्ये उपमानोपमेयभावः कल्प्यते, अर्थात् सादृश्यं कल्प्यते। अन्यथा किमर्थं शिवपरकः अर्थः इति प्रश्नः भवति। यथा मया उक्तं, पुष्पमानयतु इत्येतत् पुष्पेण साकं फलमपि आनीतम्। प्रश्नः भवति, कुतः? बुद्धिमतः कार्यम् एतत्। तर्हि बुद्धिमतः कार्यं यत्किञ्चित् प्रयोजनकं भवति, विना प्रयोजनकं न भवति। पार्वतीवल्लभस्य वर्णनम् असम्बद्धं मा प्रसाङ्क्षी, असम्बद्धम् इति मा प्रसजेत्, असम्बद्धता प्रसक्तिः मा भवेत्। तस्मात् किं क्रियते? ईश्वरभानुदेवयोरुपमानोपमेयभावः कल्प्यते। भानुदेवनृपतिः उपमेयः, ईश्वरः उपमानम्। भानुदेवनृपतिः उपमेयः, शिवः उपमानं भवति। मुखम् उपमेयं, चन्द्रः उपमानं। तद्वत् वर्णनार्थं प्रकृतं वर्ण्यं यत् स्वीक्रियते तत् उपमेयम्। तद्वर्णनपोषणार्थम् अप्रकृतं किञ्चित् चन्द्रादिकं स्वीक्रियते तत् उपमानम्। अत्र शिवः उपमानं, भानुदेवनृपतिः प्रकृतत्वात् वर्ण्यत्वात् उपमेयम्। उपमेयः भानुदेवनृपतिः। ईश्वरभानुदेवयोरुपमानोपमेयभावः अस्ति, अर्थात् सादृश्यं कल्प्यते। तस्मात् किं जातं? तस्मात् अत्र उमावल्लभः उमावल्लभ इव, सादृश्यं यदा जातम्, उमावल्लभः भानुदेवनृपतिः उमावल्लभः इव शिवः इव इत्युपमालङ्कारो व्यङ्ग्यः। व्यङ्ग्य अर्थः यः अस्ति, प्रतीयमानः व्यङ्ग्यार्थः यः अस्ति, व्यङ्ग्यार्थः उपमालङ्कारात्मकः। तस्मात् अलङ्कारध्वनिः, अलङ्कारः अत्र ध्वन्यते। अलङ्कारो नाम कः इति पूर्वस्मिन् वर्षे दृष्टमस्ति भवद्भिः। उपमा, उत्प्रेक्षा, रूपकम् इत्यादि अलङ्काराणां दर्शनं कृतमस्ति। अलङ्कारात्मकः अयमर्थः। यदि उपभोगक्षमः आसीत् तर्हि तिष्ठ इत्यत्र कोऽपि अलङ्कारः नास्ति। सामान्यः अर्थः मैटर्, विषयः। अलङ्कारात्मकः अयमर्थः। तस्मात् अलङ्कारध्वनिः। कः अलङ्कारः? उपमालङ्कारः अस्ति, उपमालङ्कारध्वनिः। कदाचित् उत्प्रेक्षाध्वनिः भवति, रूपकध्वनिः भवति, नानाध्वनयः भवति, अलङ्कारध्वनयः। तर्हि शब्दशक्तिमूलकः अलङ्कारध्वनिः दुर्गालङ्कितविग्रहो इत्यादि श्लोके अस्ति। स्वान् पुनः कण्ठपाठस्य आवश्यकता नास्ति। प्राक् कण्ठस्थीकृत एव श्लोकः अत्र स्वीकृतः।
कैश्चिदुक्तं पूर्वपरिच्छेदे कुत्रापि तव पद्यं तत् उद्धृतं सम्यक् न स्मर्यते, पुनः दीर्घः श्लोकः भवति, मास्तु अन्यदुदाहरणं किमपि दीयतां तर्हि स्वीकरोतु। अमितः समितः प्राप्तैः उत्कर्षैः हर्षदप्रभो वैतः सहितः साधु येषोभिरसतामसि। लघुश्लोकं दत्तम्। कस्यचित् राज्ञः एव वर्णनम् एतत्, भानुदेवस्य वा न ज्ञायते, कस्यचित् वर्णनम्। प्रभो इति सम्बोधनं, हे प्रभो हर्षद, हर्षद हर्षं ददाति इति हर्षद। समितः प्राप्तैः, प्राप्तैः लब्धैः उत्कर्षैः श्रेष्ठता गुणैः भवान् अमितः समितः भवति वा? अमितः अनलिमिटेड, समितः लिमिटेड। एकस्मिन्नेव काले एकः पदार्थः विरुद्धधर्मद्वयात्मकः न भवति। यानं गच्छति तिष्ठति एकस्मिन् क्षणे न भवति, भिन्नभिन्नक्षणे तु सम्भवति। गच्छति तिष्ठति इति न भवति। अमितः समितः इति कथयति। साधु यशोभिः साधु कीर्तिभिः समीचीन कीर्तिभिः त्वम् असतां दुर्जनानां अहितः सहितः, हितरहितः अपि अस्ति हितयुक्तः अपि अस्ति। डबल गेम करोति इत्यर्थः। दुष्टानां रक्षणं शिक्षणं च करोति चेत् साधु कीर्तिमान् राजा इत्थं न करोति। असताम् असि, असि त्वम् असि, अस्तिस्तः सन् असि। विरुद्धार्थः विरोधाभासालङ्कारः अत्र विरोधाभासालङ्कारः ध्वन्यते। आभासत्वे विरोधस्य विरोधाभास उच्यते। विरोधस्य आभासः वस्तुस्थितेन आपाततः प्रतीतिः आभासः इति उच्यते। दूरतः वृक्षस्य कञ्चित् मूलखण्डः दृश्यते, तद्दृष्ट्वा भूतः उपविष्टः अस्ति वा इति, मार्गदूरे भूतः उपविष्टः अस्ति वा, किञ्चित् सम्यक् परिशीलितवान्, भूतः नास्ति। आपाततः भूतप्रति तद्भूत आभासः। आभासः इत्यस्य तात्पर्यं वस्तुतः प्रतीतिः, तत्त्वतः प्रतीतिः नास्ति। विरोधः आभासते, अस्ति इव दृश्यते, वस्तुतो नास्ति इति भावः। तस्य विरोधाभासालङ्कारः उच्यते। सः अलङ्कारः अत्र अस्ति। कश्चित् प्रियतमां वर्णितवान्, विनापि तन्विहारेण श्लोकवाक्यं सम्यक् न स्मरामि, अर्थं स्मरामि। भवद्भिः ज्ञायते वा? विनापि तन्विहारेण
विनापि तन्विहारेण वक्षोजौ तव हारिणम्। हे तन्वी, हारेण विना अपि तव वक्षोजौ तव स्तनौ हारिणौ हारवन्तौ चेत् हारः अस्ति वा हारः नास्ति, विरोधाभासः। हारः नास्ति चेदपि हारी कथमेति? विरोधः अस्ति वाक्ये। प्रियतमा किञ्चित् कोशादिकं जानाति स्म प्रायः, सा गृहीतवती। हारेण विना अपि तव वक्षोजौ हारिणम् आकर्षणशीलौ। मनोहारी इत्यादि शब्दप्रयोगः क्रियते खलु हारिणम्, अट्राक्टिव् इत्यस्मिन् अर्थे। हारं संस्थाप्य अट्राक्षन् अन्यत्, हारं विनापि अट्राक्षन् इति वर्णनं कृतम्। विनापि तन्विहारेण वक्षोजौ तव हारिणम्। यदा अन्यः अर्थः स्फुरति तदा विरोधः अपगच्छति। वास्तविकार्थः यदा स्फुरतः विरोधः अपगतो भवति। अत्रापि तथैव विरोध आभासः। इदानीम् एवमर्थः अमितः समितः इति विरुद्धौ शब्दौ विवस्तः, किन्तु तथा नास्ति। समितः समित् समितौ समितः शब्दस्य समित् नाम युद्धम्। समित् समिति समितिः इत्यस्यापि युद्धमित्यर्थः। समित् इत्यपि समितिः, समितिः सभा परिषत् इत्यादि अर्थः अपि अस्ति, युद्धमित्यर्थः। समितिञ्जय इत्यादि प्रयोगाः। समितिञ्जय समितः युद्धतः प्राप्तैः लब्धैः उत्कर्षैः महत्वगुणैः महागुणैः अमितः त्वं प्रभो, अमितः त्वं। युद्धे महान् शूरः, तत्रापि युद्धं कृतवान्, तत्रापि युद्धं कृतवान्, तत्रापि युद्धं कृतवान्। तस्मात् कारणात् युद्धकारणात् तेन बहवः उत्कर्षाः श्रेष्ठगुणाः प्राप्ताः, समितः प्राप्ताः। तेण्डुल्कर् इत्याद्याः क्रीडाङ्गणतः उत्कर्षं प्राप्तवन्तः। क्रीडाङ्गणे तेषाम् उत्कर्षः, अस्य युद्धे उत्कर्षः, युद्धतः उत्कर्षप्राप्तिः अस्ति लोके। समितः युद्धतः प्राप्तैः लब्धैः उत्कर्षैः त्वम् अमितः हे प्रभो, अनन्तः अस्ति। पुनः साधु यशोभिः साधु कीर्तिभिः त्वम् असतां दुर्जनानां न साधु यशोभिः सहितः त्वं साधु कीर्तिभिः युक्तः त्वम् असतां दुर्जनानाम् अहितः शत्रुः अस्ति। विरोधः एव नास्ति अस्मिन् अर्थे। विरोधः यः अस्ति, विरोधवाचकः शब्दः अस्ति वा श्लोके? विरोधः शब्दप्रयोगः तु नास्ति, तर्हि विरोधः न वाच्यः। अनुभूयते प्रतीयते तर्हि व्यङ्ग्यः। विरोध एव अत्र चमत्कारकारकः। विनापि तन्विहारेण वक्षोजौ तव हारिणम् इत्यत्र विरोधम् अनुभूय परं वास्तविकार्थः ज्ञायते चेदेव चमत्कारः भवति। विरोधः चमत्कारः, विरोधः नास्ति चेत् चमत्कारः एव नास्ति। अस्मिन् श्लोके कः चमत्कारः? विरोधः वाच्यः अस्तु, अरे वाचकं विना वाच्यः न तिष्ठति। वाचकः कः? विरोधस्य। विरोधः
परिपन्थित्वं विरुद्धं वैपरीत्यम् एवं किमपि शब्दः न कोऽपि शब्दः अस्ति चेत् सः अर्थः वाच्य वाचकं विना अर्थः प्रतीयमानश्चेत् सः व्यङ्ग्यः विरोधः अत्र व्यङ्ग्यः तस्मात् सः लिखति अत्र अमितः इत्यादौ अपिशब्दाभावात् विरोधाभासो व्यङ्ग्यः अपिशब्दः अस्ति चेत् न व्यङ्ग्यः सत्यम् एतत् सर्वं भवताम् अलङ्काराध्ययनम् अस्ति चेत् भवति भवान् अमितः अपि समितः प्राप्तैरुत्कर्षैर्हर्षदप्रभो अपि इति शब्दः योज्यते चेत् विरोधः स्पृष्टो भवति एषः कृशः अपि बलिष्ठः कार्श्यं बलिष्ठत्वं विरुद्धौ द्वौ धर्मौ तयोः वाचकत्वेन अपिशब्दः प्रयुक्तः तस्य विरोधस्य अपि इति शब्देन विरोधः उच्यते अयं कृशः अपि बलिष्ठः एषः सुन्दरः अस्ति चेदपि दुष्टः विरुद्धधर्मयोः प्रतिपादने क्रियमाणे अपिशब्दः प्रयुज्यते अपिशब्दप्रयोगाभावात् विरोधाभासः व्यङ्ग्यः न वाच्यः विरोधस्तु प्रतीयते चेत् वाच्यस्तरे न वाच्यस्तरे व्यङ्ग्यस्तरे प्रतीयते व्यङ्ग्यस्य अलङ्कार्यत्वेपि ब्राह्मणश्रवणन्यायादलङ्कारत्वम् उपचर्यते तदा कैश्चित् पृष्टम् अलङ्कारध्वनिः इति तु न सम्यक् सम्यक् प्रश्नं पृष्टवन्तः वाच्यार्थः अत्रैव लक्ष्यार्थः व्यङ्ग्यार्थः अलङ्काराः ये सन्ति उपमा रूपकम् इत्यादयः अलङ्काराः वाच्यस्तरीयाः रसम् अलङ्कुर्वन्ति व्यङ्ग्यस्तरीयम् अर्थं वाच्यस्तरे स्थित्वा अलङ्कुर्वन्ति तस्मात् अलङ्काराः अलङ्कार्यः व्यङ्ग्यस्तरीयः अलङ्कार्यः एते अलङ्काराः हारः अलङ्कारः द्वारम् अलङ्कार्यम् इदानीं किं जातमस्ति अलं करोति इति अलङ्कारः अन्यं कञ्चित् पदार्थं शोभितं करोति अलङ्कारः अत्र उमावल्लभ इव इत्याकारकः अलङ्कारः कमर्थम् अलङ्करोति कमपि न अलङ्करोति स एव शिखरस्थाने अस्ति शिखरस्थानीयः सः अर्थः कमलङ्करोति कमपि न अलङ्करोति तस्मात् अलङ्कार इति शब्दप्रयोगः तत्र न युज्यते सेवकः इति कश्चित् शब्दः सेवते यः सः सेवकः यः सेवते सः सेवकः नुल् प्रत्ययः खलु सेवकः सेवनकर्ता कदाचित् स एव सिंहासने स्थितः सेवकः सिंहासने अस्ति इति उच्यते वा सेवक इति उच्यते चेत् कं सेवते अरे सः सेव्यते सः सेव्यः इदानीं न सेवकः एवमेव अलङ्कारः अलङ्कुर्वन् नीचस्थाने अपि सम्प्रति व्यङ्ग्यस्तरे स्थित्वा अलङ्कार्यो जातः किन्तु भवद्भिरुच्यते अलङ्कारध्वनिः अलङ्कार इति न वक्तव्यं सिंहासने स्थितस्य यथा सेवकः इति न युज्यते दर्पणकारेरुक्तं भवता साधु पृष्टम् वस्तुतः अलङ्कार्यः अर्थः
इदानीं तस्य अलङ्कारत्वं नास्ति, अलङ्कार्यः, किन्तु ब्राह्मणश्रवणन्यायेन अलङ्कारध्वनिः। कश्चित् ब्राह्मणः आसीत्, सः किञ्चित् बुद्धिजीवी आसीत्, किञ्चित् कम्युनिस्ट् तादृशः। पुस्तकानि पठितवान्, गीताग्रन्थं दृष्टवान्, साप्ताहिकपत्रिका अपि एतदपेक्षया सम्यक् वर्तते क्षिप्तवान्, वेदपुस्तकं गृहीतवान्, तद् न्यूस् पत्रिका एव अस्ति इति बुद्धिजीवी, मूलतः ब्राह्मणः। एतत् सर्वं तस्य सम्यक् न ज्ञातं, तस्मात् एतत् सर्वं सम्यक् नास्ति चिन्तितवान्। ततः परं बौद्धग्रन्थान् दृष्टवान्, बहु सम्यक् अस्ति। यथा अशोकचक्रवर्ती, अशोकः अपि तादृशः। भगवद्गीतां दृष्टवान् सम्यक् नास्ति, ब्रह्मसूत्राणि दृष्टवान् सम्यक् नास्ति, कालिदासग्रन्थाः सम्यक् नास्ति, किमपि सम्यक् नास्ति। बौद्धधर्मं स्वीकृतम्। अयं बुद्धिजीवी अपि तादृशः, मूलतः ब्राह्मणः इति ग्रामे प्रसिद्धः। एकमेव तत् गृहमासीत् ग्रामे, तत्र एकः एव ब्राह्मणः, सः ब्राह्मणः इति उच्यते। तदा अयं वैदिकधर्मः सम्यक् नास्ति इति कृत्वा बौद्धधर्मं स्वीकृतः। बौद्धधर्मस्वीकारात् परं सन्यासी संवृत्तः अयं श्रमणः इत्युच्यते। बौद्धसन्यासिनः नाम श्रवणः। बौद्धसन्यासस्वीकारानन्तरं किञ्चित् वर्षानन्तरं ग्रामप्रदेशमागतवान्। तदा अन्ये उक्तवन्तः, आगतः खलु ब्राह्मणश्रमणः, सम्प्रति न ब्राह्मणः, पूर्वं ब्राह्मणः, सम्प्रति तु श्रमणः, किन्तु पूर्वब्राह्मण्यस्मृतिबलात् ब्राह्मणश्रमणः इति उच्यते। इदानीं न ब्राह्मणः, श्रवणः बौद्धभिक्षुः। मुखं चन्द्र इव इत्युपमालङ्कारः इति अस्माभिः असकृत् उच्यते, बाहुल्येन व्यवहारः क्रियते। तत् सादृश्यात् उमावल्लभ इव इति अर्थे स्फुरते सति उपमालङ्कारः इति पूर्वस्मृतिबलात् उच्यते। वस्तुतः एषः सम्प्रति श्रमणः न ब्राह्मणः। एवम् अयम् अर्थः उमावल्लभ इव इत्याकारकया अर्थः अस्ति। अयं वस्तुतः अलङ्कार्यः, अलङ्कार्यध्वनिः इति वक्तव्यम्। अलङ्कारध्वनिः इति सामान्यो व्यवहारः अस्माभिः क्रियते। ब्राह्मणश्रवणन्यायेन व्यङ्ग्यस्य अलङ्कार्यत्वेऽपि व्यङ्ग्यभूतस्य अस्य अर्थस्य अलङ्कार्यत्वे अपि ब्राह्मणश्रवणन्यायात् अलङ्कारत्वम् उपचर्यते, गौणतया उच्यते।